ॐ श्री गुरुभ्यो नमः। ॐ श्री गुरुभ्यो नमः। ॐ श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। Now we are practicing chapter 3, 38th verse. धूमेनाव्रियते वह्निः, धूमेनाव्रियते वह्निः, धूमेनाव्रियते वह्निः, धूमेनाव्रियते वह्निः, धूमेनाव्रियते। व्रियते, ते दीर्घम is there. Okay. धूमेन धूमेनाव्रियते वह्निः, धूमेनाव्रियते वह्निः, धूमेनाव्रियते वह्निः, धूमेनाव्रियते वह्निः, धूम। who is stressed one. Everything got dirghas only, so that's why we need not worry. Dhumena vriyate vahnihi. Ma'am, it's vahnihi, right? Ah, vahnihi, because we are doing vibhajana. Otherwise, vahni yatha the show that like that it comes. But Okay, we are doing vibhajan for the rhythm. Okay. okay. Dhu, Dhume, that is stressed dha, so that is the only one. Dhumena vriyate vahnihi. धूमेनाव्रियते वह्निः, धूमेनाव्रियते वह्निः, धूमेनाव्रियते वह्निः। यथा दर्शो मलेन च, यथा दर्शो मलेन च, यथादर्शो मलेन च, यथादर्शो मलेन च, यथादर्शो मलेन च, धूमेना व्रियते वह्निः, यथा दर्शो मलेन च. धूमेनाव्रियते वह्निः, यथादर्शो मलेन च, धूमेनाव्रियते वह्निः, यथादर्शो मलेन च। Okay, another one more time. धूमेनाव्रियते वह्निः, यथादर्शो मलेन च, Yatha, that stressors should not be forgotten. Okay. Yatha darsho malena cha. यथादर्शो मलेन च, Okay. धूमेना व्रियते वह्निः, यथा दर्शो मलेन च. धूमेनाव्रियते वह्निः, यथादर्शो मलेन च, धूमेनाव्रियते वह्निः, यथादर्शो मलेन च, यथोल्बेनावृतो गर्भः, यथो यथोल यथोल यथोल्बेनावृतो गर्भः. यथोल्बेनावृतो गर्भः, Tho, the th is stressed one. Okay. okay. यथो यथो यथोल्बेनावृतो यथोल्बे यथोल् यथोल्बेनावृतो गर्भः. Ma'am, in Garbha, B is stress. Stressed one only. Stressed Okay. one. Okay. Yet, okay. Yatho, yatho. Okay. Okay. यथोल्बेनावृतो गर्भः. यथोल्बेनावृतो गर्भः, यथोल्बेनावृतो गर्भः, यथोल्बेनावृतो गर्भः, तथा तेनेदमावृतम्, तथा तथा तेनेदमावृतम्. तथा तेनेदमावृतम्, तथा तेनेदमावृतम्। One more time.
तथा तेनेदमावृतम् यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् यथोल्बेनावृतो गर्भः तथा तेनेदवा तेनेदमावृतम् यथोल्बेनावृतो गर्भः तथा तथा तेनेदमावृतम् तथा. यथोल्बे See, the tha sound should be heard. Okay. Tatha. यथोल्बेना यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् धूमेनाव्रियते वह्निः यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् धूमेनाव्रियते वह्निः यथा दर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् धूमेनाव्रियते वह्निः हा. यथा दर्शो मलेन च तथा यथा यथो यथो यथोल्बे यथो धूमेनाव्रियते वह्निः तथा दर्शो मलेन च यथोल्बेनावृतो गर्भः तथा यथोल्बेना यथोल्बेनावृतो गर्भः तथा तथा तेनेदमावृतम् तेनेदमावृतम्. तथा One more two तेने times you tell. Okay, I will tell you. Just repeat for another two times. And धूमेनाव्रियते वह्निः यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम्. धूमेनाव्रियते वह्निः तथा दे सॉरी मैम धूमेनाव्रियते वह्निः यथा तर्शो मलेन च यथो बेलावृत गर्भः तथा ते दे ते तथा ते तेनेदमावृतम्. नेदमावृतम् One more time I will tell. You just catch it up. Okay? You tell two times and then we can. ओके मैम धूमेनाव्रियते वह्निः यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम्. धूमेनाव्रियते वह्निः तथा यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् धूमेनाव्रियते वह्निः यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् तेनेद तेदेन not तेनेदमावृतम्. One more time. धूमेनाव्रियते वह्निः तथा दर्शो यथा मलेन यथा. It's not तथा यथा. ओके धूमेनाव्रियते वह्निः यथा दर्शो मलेन च यथा यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् धूमेनाव्रियते वह्निः यथा दर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् Very good. Hari Om Tat Sat.